प्राचीनकाले कोसलदेशे सुमन्त्रः नाम राजा राज्यपरिपालनं करोति स्म। सः शरीरेण मनसा च दुर्बलः आसीत्। सुमन्त्रस्य पूर्वजाः अत्यन्तं शक्तिशालिनः आसन्। ते अपूर्वाः शक्तीः सम्पाद्य तासां साहाय्येन उत्तमरीत्या प्रजाः परिपालितवन्तः आसन्। सुमन्त्रस्य पिता मरणसमये सुमन्त्रं तासां शक्तीनां विषयम् उक्त्वा एतेषां साहाय्येन सम्यक् राज्यं पालयतु इति बोधितवान् आसीत्। किन्तु दुर्बलः सुमन्त्रः कदापि तासां शक्तीनाम् उपयोगं न कृतवान्। यदा मरणकालः सन्निहितः तदा सुमन्त्रः स्वपुत्रौ आहूय पुत्रौ अहम् अत्यन्तं दुर्बलः आसम् इति कारणेन उत्तमरीत्या राज्यपरिपालनं कर्तुं न शक्तः। अतः मम जीवने अहं कीर्तिम् अपि न सम्पादितवान्। यद्यपि पूर्वजैः सम्पादिताः अपूर्वाः शक्तयः आसन्, तथापि अहं तासाम् उपयोगं न कृतवान्। अतः भवन्तौ वा तासाम् उपयोगं कृत्वा सम्यक् राज्यपरिपालनं कृत्वा यशोमन्तौ भवताम् इति मम इच्छा। राज्यस्य उत्तरस्यां दिशि योजनदूरे गहनारण्ये रक्तपर्वताः सन्ति। तेषां पर्वतानां पूर्वभागे अस्माकं कुलदेवतायाः कालिकायाः मन्दिरम् अस्ति इति भवन्तौ जानीतः एव। अस्मिन् मन्दिरे गर्भगृहे देव्याः पादस्य समीपे कुङ्कुमपात्रसदृशं लघु कीलकम् अस्ति। यदि तस्य नोदनं क्रियते तर्हि अन्तर्गृहं गन्तुं कश्चन मार्गः दृश्यते। तस्मिन् अन्तर्गृहे परमान्नदं कांस्यपात्रं मन्त्रिताः अक्षताः च सन्ति। अक्षताः आनीय कालिकादेवीं स्मृत्वा यदि भूमौ क्षिप्यते तर्हि सहस्रशः सैनिकाः उत्पद्यन्ते। तस्य सैन्यस्य साहाय्येन अन्यानि राज्यानि जित्वा राज्यं विस्तारयितुं शक्यते। अक्षय्यपात्रस्य साहाय्येन प्रजाः बुभुक्षया यथा पीडिताः न स्युः तथा सुखेन परिपालनं क्रियताम्। यदि कदापि क्षामः अनावृष्टिः इत्यादिकं भवेत् तर्हि भवतोः अन्यतरः शुचिर्भूतः सन् कालिकादेव्याः उपासनं कृत्वा तस्याः हस्ते विद्यमानं खड्गं राज्यं प्रति यदि आनयेत् तर्हि खड्गस्य महिम्ना वृष्टिः भविष्यति। किन्तु एकः विषयः स्मरणीयः यत् अक्षतानां साहाय्येन ये सैनिकाः उत्पद्यन्ते तेषाम् आहारे कदापि न्यूनता न भवेत्। आहारः किञ्चित् न्यूनः भवति चेदपि ते पुनश्च अक्षतरूपेण परिवृत्ताः भविष्यन्ति इति उक्तवान्। सुमन्त्रस्य मरणानन्तरं ज्येष्ठः पुत्रः सुकेशः राजा अभवत्। केषाञ्चित् दिनानाम् अनन्तरं कदाचित् अनावृष्टिकारणेन राज्ये धान्यवर्धनम् एव न अभवत्। बहुजनाः आहारस्य अभावतः मरणं प्राप्तवन्तः। तस्मिन् एव काले दुर्भिक्षदेवता अपि राज्यं प्रविष्टवती इति कारणेन वृष्टिः सर्वथा न आगता एव। अनन्तरकाले दुर्भिक्षदेवतायाः आगमनेन जनजीवनम् इतोपि दुस्तरम् अभवत्। वृद्धाः मन्त्रिणः सम्भूय राजानं सुकेशं निवेदितवन्तः। प्रभो, कृपया कालिकामन्दिरं गत्वा भवान् देव्याः खड्गम् आनयतु। तेन राज्ये वृष्टिः भविष्यति। वृष्टिः भविष्यति चेत् दुर्भिक्षदेवता अपि पलायनं करिष्यति। प्रजाः च सुखेन जीवितुं शक्ताः भविष्यन्ति इति। तेषां वचनम् अङ्गीकृत्य सुकेशः यदा गमनाय सज्जतां कुर्वन् आसीत् तदा तस्य अनुजः सुकीर्तिः अहम् अपि भवता सह आगच्छामि इति उक्तवान्।
तदा सुकेशः तस्य उपेक्षां कुर्वन् अहम् अश्वारोहणं जानामि, तत्र गमनस्य मार्गम् अपि जानामि, मया सह 100 सैनिकाः अपि आगमिष्यन्ति, अतः भवतः आवश्यकता नास्ति मम इति उक्त्वा ततः प्रस्थितवान्। यदा सः वनस्य क्रमणं कुर्वन् आसीत् तदा चक्रवातवत् दुर्भिक्षदेवता तत्र उपस्थाय तान् अवरुद्धवती। तस्याः वेगस्य कारणेन वृक्षाः सर्वे कम्पन्ते स्म। अनुक्षणं सैनिकाः स्वहस्तेषु विद्यमानानि आयुधानि बाणान् च तस्याः उपरि क्षिप्तवन्तः, किन्तु ततः कोऽपि परिणामः न जातः। तैः प्रयुक्तानि आयुधानि बाणान् च निवारयन्ति दुर्भिक्षदेवता कालिकादेव्याः खड्गस्य आनयनेन विना वृष्टिः न भविष्यति। यावत् वृष्टिः न भविष्यति तावत् अहं सुखेन अत्र जीवितुं शक्नोमि। अतः कालिकामन्दिरं प्रति प्रस्थितान् भवतः सर्वान् अहम् अग्रे गन्तुं न त्यक्ष्यामि इति वदन्ती उफ् इति मुखेन वायुं ध्मात्वा झञ्झावातं सृष्टवती। तेन झञ्झावातेन राजा सैनिकाः च शुष्कपर्णवत् उड्डीय राजधान्याः सीमायां पतितवन्तः। पुनः अग्रे गमनाय तान् न त्यक्तवती एव सा दुर्भिक्षदेवता। एतत् ज्ञातवान् सुकीर्तिः एतादृशविषये साहसेन किमपि नाप्रयोजनम्। महत्मैन्यादिबलम् अत्र उपकारकरं न भवति। उपायेन जागरूकतया व्यवहारः कृतः चेत् कार्यं साधयितुं शक्येत इति विचिन्त्य अनन्तरदिने एकाकी एव कालिकामन्दिरं प्रति प्रस्थितवान्। दिने सः बहिः स्थित्वा रात्रौ अरण्यं प्रविश्य मन्दिरं प्रति गतवान्। गाढां निद्रां कृतवती दुर्भिक्षदेवता सुकीर्तेः आगमनं न ज्ञातवती एव। कालिकामन्दिरं गतः सुकीर्तिः सरोवरे स्नानं कृत्वा भक्त्या कालिकादेवीम् अर्चित्वा तस्याः हस्ते विद्यमानं खड्गं स्वीकृत्य प्रस्थितवान्। अनुक्षणम् आकाशे मेघाः उद्भूताः भूमिम् एव प्लावयन्ति इव वृष्टिः अपि आरब्धा। निरन्तरं दिनत्रयं यावत् यदा वृष्टिः आगता तदा सुकीर्तिः खड्गं पुनः नीत्वा देव्याः हस्ते एव स्थापितवान्। तावती काले राज्ये सर्वत्र कूपाः, सरोवराणि, नद्यः च जलेन पूर्णाः आसन्। वृष्ट्याः आगमनेन दुर्भिक्षदेवता अपि अनन्यगतिकया ततः पलायनं कृतवती। प्रजाः सर्वे सुकीर्तिं बहुधा श्लाघितवन्तः। सर्वत्र सुकीर्तेः प्रसिद्धिं दृष्ट्वा सुकेशे असूया उत्पन्ना। सः चिन्तितवान् यत् सुकीर्तिना कृतात् कार्यात् अपि श्रेष्ठं कार्यं कृत्वा मया प्रजानां श्लाघनं प्राप्तव्यम् इति। एवं विचिन्त्य सः अनन्तरदिने प्रातःकाले एव कालीमन्दिरं प्रति गतवान्। तत्र अन्तर्गृहतः अक्षयपात्रं स्वीकृत्य राजधानीम् आगत्य सः सडिण्डिमघोषम् उद्घोषणं कारितवान्। भोः प्रजाः, भवद्भिः उदरनिमित्तम् अहर्निशं बहुधा क्लेशः अनुभोक्तव्यः भवति। अतः महाराजेन भवतां निमित्तं पञ्चभक्ष्यपरमान्नानां व्यवस्था कृता अस्ति। भवद्भिः श्वः आरभ्य राजभवनं प्रति आगम्यते चेत् पर्याप्तम्। तत्र भोजनं सिद्धं लभ्यते। भवन्तः दिने त्रिवारम् अपि आगत्य भोजनं कर्तुम् अर्हन्ति इति। अनन्तरदिनतः राजभवने भोजनव्यवस्था आरब्धा। जनाः सर्वे प्रातः मध्याह्ने रात्रौ च आगत्य यथेष्टं भुक्त्वा कार्येण विना यथेष्टं निद्रां कुर्वन्ति स्म। एवं सति अचिरात् एव सर्वाः प्रजाः अलसाः सञ्जाताः। अहोरात्रं निद्रां कृत्वा ते उन्मत्ताः इव अभवन्।
तदा कदाचित् राज्ये भ्रमणाय गतवान् सुकेशः पर्यटनसमये श्मशानसदृशतां गतं राज्यं दृष्ट्वा दिग्भ्रान्तः अभवत्। कृषिकार्यं पशुपालनादिकं च सर्वथा स्थगितम् आसीत्। यदा सः मन्त्रिणः आहूय तान् कारणं पृष्टवान् तदा ते उक्तवन्तः, राजन्, भवान् अविचार्य सहसा निर्णयं यत् स्वीकृतवान् तत् युक्तं न अभवत्। तस्य अक्षय्यपात्रस्य आनयनेन एव तादृशी परिस्थितिः उत्पन्ना अस्ति। तेन किञ्चिदपि प्रयोजनं न अभवत्। विवेकिनः सर्वे भवन्तं बुद्धिहीनं भावयन्तः सन्ति। अतः भवता अधुना किमपि अपूर्वं कार्यं कृत्वा जनानां प्रीतिः सम्पादनीया। अन्यथा प्रजाः केषुचित् एव दिनेषु भवतः अनुजम् एव अधिकम् इच्छेयुः इति। अनुजस्य नाम श्रवणेन एव कुपितः सुकेशः अनुक्षणम् अक्षय्यपात्रं नीत्वा मन्दिरे अन्तर्गृहे संस्थाप्य ततः अक्षताः आनीय सर्वत्र भूमौ क्षिप्तवान्। अनुक्षणं तत्र सहस्रशः सैनिकाः उत्पन्नाः। अनन्तरं सुकेशः मन्त्रिणः सेनाधिपतीन् च आहूय तेषां सभाम् आयोज्य, अधुना मम समीपे महती सेना अस्ति। अतः तस्याः साहाय्येन अहं प्रतिवेशिराज्यानि सर्वाणि जेतुं शक्ष्यामि, चक्रवर्ती अपि भविष्यामि। तेन सह अपारा सम्पत्तिः अपि आस्मदधीना भविष्यति। अतः जैत्रयात्रार्थं सर्वाः सज्जताः क्रियन्ताम्। सर्वत्र जयः यदा प्राप्यते तदा मम पराक्रमः कीदृशः इति प्रजाः अपि ज्ञास्यन्ति इति उक्तवान्। योजनायाः सज्जीकरणस्य अनन्तरं 10 दिनाभ्यन्तरे अन्यराज्यस्य उपरि आक्रमणात् पूर्वमेव धान्यागारे विद्यमानः आहारसङ्ग्रहः, कोशे विद्यमानं धनं च व्ययितम् अभवत्। तदा सुकेशः समस्यां सम्मुखीकर्तुम् अशक्नुवन्। यदा चिन्तयन् आसीत् तावती काले एव सर्वे सैनिकाः अक्षतरूपेण परिवर्तिताः अभवन् एव। तेन सुकेशः उन्मत्तः इव एव व्यवहरन्, मम राज्यमपि मास्तु, ततः उत्पद्यमानाः समस्याः अपि न अपेक्षिताः, राज्यं मम अनुजाय यच्छन्तु, सः यथेष्टं शासनं करोतु नाम, मम तु अधुना विश्रान्तिः आवश्यकी इति उक्त्वा ततः निर्गतवान् एव। अनुक्षणं मन्त्रिणः सेनाधिपतयश्च सुकीर्तेः समीपं गत्वा प्रवृत्तं सर्वं निवेद्य, महाराज, भवता अधुना मन्दिरं गत्वा अक्षय्यपात्रम् आनीय अक्षताः सैनिकरूपेण पुनश्च परिवर्तनीयाः। पश्चात् युद्धं कृत्वा सर्वान् जित्वा चक्रवर्तिना भवितव्यम् इति प्रार्थितवन्तः। तदा विवेकी सुकीर्तिः तेषां प्रार्थनाम् अनङ्गीकुर्वन् उक्तवान्, इदानीं समस्या या अस्ति सा आदौ परिहरणीया अस्ति। मया तु चक्रवर्तिना भवितव्यं नास्ति। अक्षय्यपात्रस्य कारणेन एव राज्ये सर्वे अलसाः सञ्जाताः सन्ति। प्रजाः सर्वाः यदि पुनश्च स्ववृत्तिम् आरभन्ते तर्हि सर्वं सम्यक् भविष्यति। अतः सर्वत्र उद्घोषणं कारयन्तु यत् अद्य आरभ्य एव राज्ये सर्वैः स्ववृत्तिः आरब्धव्या, अन्यथा कारागृहे कठिनशिक्षा अनुभोक्तव्या इति। मन्दिरे यानि अपूर्वाणि वस्तूनि सन्ति तानि तत्रैव भवन्तु। यदा दुर्भिक्षादयः अपरिहार्याः समस्याः उद्भविष्यन्ति तदा एव तेषाम् उपयोगः करणीयः इति। सुकीर्तेः वचनेन सन्तुष्टाः मन्त्रिणः सेनाधिपतयश्च, राजन्, भवतः आज्ञां वयं शिरसा पालयिष्यामः। इदानीम् एव राज्ये सर्वत्र उद्घोषणं कारयिष्यामः यत् सर्वैः 24 घण्टाभ्यन्तरे स्वकार्यस्य आरम्भः करणीयः।
अन्यथा कठिनदण्डः विधीयते इति उक्तवन्तः। तदनुगुणम् एव राज्ये उद्घोषणं कारितम्। तादृशम् उद्घोषणं श्रुत्वा प्रजाः सर्वाः आलस्यं परित्यज्य कार्यम् आरब्धवत्यः। पश्चात् सुकीर्तिः उत्तमरीत्या राज्यपरिपालनं कुर्वन् प्रजाः च पुत्रवत् पश्यन् अग्रजेन सह दीर्घकालं यावत् आनन्देन जीवितवान्। कथा समाप्ता।